नमः त्रिनेत्रसंशुद्धदक स्तनस्नानन्ते धारतरङ्गतिर्पञ्चामृतम् अभिषेकपूजां च करिष्ये। ॐ नमः शिवाय, ॐ नमः शिवाय। हरिः ॐ। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः, गुरुः परं ब्रह्म तस्मै श्रीगुरवे। सर्वलोकानां विषये भवरोगिणां हृदये सर्वविद्यानां दक्षिणामूर्तिगङ्गणाधिपतिमहं सरस्वती नमः। त्रिनेत्रस्मः आवाहयामि। त्वां त्रैलोक्यकुटिम्बिनीं सुरजां वन्दे मुकुन्दप्रियां। शुद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मी प्रसन्नमधुरदा महालक्ष्मी देवता अष्टलक्ष्मी देवतामावाहयामि स्थापय निगृह्णन्तु। तथास्तु, तथास्तु। महा समस्तपुत्रिकस्य वासर ज्ञान सरस्वती देवता द्वारा। अक्षाद्रव्यं यज्ञोपवीतद्रव्यं यज्ञोपवीतार्थम् अक्षाद्रव्यं हरिद्रं देवी कल्याणदायिनी सौभाग्यवर्धं नित्यं कुङ्कुमं शोभनं दिव्यं सर्वदा मङ्गलप्रदमय शुभ्यन्दन गन्धद्वारा दुरादर्शं नित्यपुष्टं करिष्ये। ईश्वरीं सर्वभूतानां तामियोपसमायिनि इति परायिनि दूर्वारोहन्तु। कृष्णपुण्डरीकाणि समुद्रस्य गुरहे महाभवानि शङ्कर स्मृति वस्त्रयुक्तद्रव्यं वस्त्रयुक्मार्थमेकद्रव्यं हरिद्राचूर्णं कुङ्कुमाचूर्णपयामि श्रीगन्धान् धारयामि। गन्धशुभलङ्करणालङ्कसुगन्धः इमे पुष्पाणि सकल आराधनमः भवानि शङ्कर। चूर्णं प्रकल्पयामि, श्रीगन्धान् धारयामि। गन्धशोभरे अलङ्करणालङ्करसुगन्धः इमे अक्षन्त्वा इमानि पुष्पाणि सकल आराधनं नमः भवानि शङ्कर। हरिद्रा कुङ्कुमाद्रव्यमे श्रीगन्धान् धारयामि। गन्धशोभरे अलङ्करणार्थं वनस्पत्रदर्शनं धूपोयामृतं वेदादिवर्णसम्भूतं नाथरूपं निरामयम् अग्नवत्सकण्ठनमः भवानि शङ्कर स्वनमः। त्रिनेत्र स्वधूपमाग्रापयामि। गणगणघण्टानदं श्रावयामि। साक्षात् प्रत्यक्ष दीपं सन्दर्शनं जपे नैवेद्यं प्रोक्षापरिषिञ्चाः। త్రినేత్ర శివాలయంలోని మహాశివరాత్రి పర్వదినాన్ని పురస్కరించుకొని ఎస్ఆర్ఎస్ న్యూస్ ఛానల్ వారు ఈరోజు శివరాత్రి పర్వదినాన్ని పురస్కరించుకొని వారు ఈ న్యూస్ ఛానల్ ప్రారంభించడం జరిగింది. ఈ మహాశివరాత్రి అనేది పండుగ రోజు మహాశివుడు అనుగ్రహంతో వారి ఈ ఛానల్ని ప్రారంభించడం జరిగింది. కావున వారి ఛానల్ దినదిన అభివృద్ధి జరగాలని మహాశివుని ఆ త్రినేత్ర స్వామిని మనసారా వేడుకుంటూ వారికి, వారి టీం మెంబర్స్కి అందరికీ శివరాత్రి పర్వదినాన శ్రీ మహా త్రినేత్ర స్వామి అనుగ్రహం ఎల్లవేళలా ఉంటుంది.